ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य परिभाषाप्रकरणे वयं भवामः। अस्य प्रकरणस्य तृतीयः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः अचश्च इति सूत्रस्य उदाहरणानि दृष्टानि। तत्र ह्रस्वकार्यपक्षे एकम् उदाहरणं दृष्टं, दीर्घकार्यस्य एकम् उदाहरणं दृष्टम्, एवञ्च प्लुतकार्यस्यापि एकम् उदाहरणं दृष्टम्। सर्वस्मिन्नपि उदाहरणे तत्र अचश्च इति परिभाषा कथम् आगत्य अचः इति षष्ठ्यन्तं पदम् उपस्थापयति, अचः स्थाने एव ह्रस्वः वा दीर्घः वा प्लुतः वा भवति इति अस्माभिः दृष्टम्। तत्र ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यस्य सूत्रस्य सुवाग् ब्राह्मणकुलम् अथवा सुपाद् ब्राह्मणकुलम् इत्यादि उदाहरणे तु प्रवृत्तिः न भवति, यतः प्रातिपदिकस्य इति षष्ठीश्रवणात् अलोन्त्यस्य इति परिभाषायाः उपस्थितिद्वारा अन्त्यस्य एव तत्र अचः अथवा अन्ते स्थितस्य एव अचः तत्र ह्रस्वविधानं भवति। सुपाद् इत्यत्र अथवा सुवाग् इत्यत्र तु अन्त्यः अच् न स्वरः, तत्तु व्यञ्जनम्। अतः अत्र मध्ये विद्यमानस्य दीर्घस्य आकारस्य ह्रस्वः तु नशङ्क्यः स्यान्नाम इदं प्रातिपदिकं नपुंसकलिङ्गे इति अपि काचित् विशिष्टा व्यवस्था दृष्टा। ततः परं तत्र सूत्रम् आरब्धम्, अन्यत् परिभाषासूत्रम् आरब्धम् आद्यन्तौ टकितौ। तत्र आद्यन्तौ इत्यत्र इतरेतरयोगद्वन्द्वः दृष्टः। टकितौ इत्यस्मिन् पदे तु विशिष्टा काचित् समासव्यवस्था, नाम तत्र समासः तु यद्यपि सः एव यः भवति, परन्तु अकारः उच्चारणार्थः ट इत्यत्र पठ्यते, क इत्यत्र तु न पठ्यते। अतः विशिष्टः विग्रहः दृष्टः। टश्च कच टकौ, टकौ इतौ यस्य सः, यस्य टकौ इतौ ययोः तौ टकितौ। एवम् इतरेतरयोगद्वन्द्वगर्भबहुव्रीहि समासः अत्र दृष्टः। ततः परं सूत्रार्थः दृष्टः। कित्कितौ यस्योक्तौ तस्य क्रमात् आद्यन्तावयवौ स्तः इति। तस्य च तत्र उदाहरणानि अपि अस्माभिः अग्रे द्रष्टव्यानि इति उक्तम्। अपि च तत्र क्रमात्, सूत्रार्थे क्रमात् इति अर्थः कुतः लब्धः इति एतदर्थं तत्र यथासङ्ख्यपरिभाषा अत्र उपस्थिता भवति, अथवा यथासङ्ख्यसूत्रं, यथासङ्ख्यमनुदेशः समानाम् इति सूत्रम् अत्र उपस्थितं भवति। ततः परम् अस्माभिः आद्यन्तौ इति पदे तत्र समासः न युज्यते इति कश्चन पक्षः आरब्धः वर्तते। तस्य पक्षस्य समाधानम् अथवा कः तत्र सिद्धान्तः, कः तत्र निर्णयः इति तु अस्माभिः अद्यतनपाठे ज्ञास्यते। एतावान् विशेषः अस्माभिः गतपाठे तृतीये पाठे ज्ञातः। इदानीं चतुर्थः पाठः परिभाषाप्रकरणस्य आरब्धः भवति। अस्मिन् पाठे तावत् वयं तमेव विषयम् अनुसरन्तः स्मः, यश्च विषयः अस्माभिः पूर्वम् आरब्धः आसीत्।
आद्यन्तौ इत्यत्र समासः न युज्यते भोः इति पूर्वपक्षी कथयति। आद्यन्तौ इत्यत्र समासः कुतः न युज्यते इति चेत् तेन उच्यते यत् इतरेतरयोगद्वन्द्वः यः भवति अथवा इतरेतरयोगः यः तत्र अर्थः भवति चकारस्य, कस्य अर्थः भवति? च इत्यस्य चत्वारः अर्थाः भवन्ति। तदस्माभिः समासप्रकरणे पठिष्यते सः विषयः इत्युक्तमेव। सामान्येन ते चत्वारः अर्थाः तदेव गतपाठेऽपि उक्ताः, सामान्यतया अधुनापि उच्यते। समुच्चयः, अन्वाचयः, तृतीयः चार्थः इतरेतरयोगः, चतुर्थश्च चार्थः समाहारः। तत्र अन्येषां विषये तु अत्र न चर्च्यते विस्तरेण, यतः अग्रैव चर्चयिष्यते इति कृत्वा। इतरेतरयोगविषये किमुच्यते? तत्र परस्परं मिलितानाम् एकत्र नाम एकस्मिन्नेव कस्मिंश्चित् विषये क्रियापदे वा अन्वयः नाम सम्बन्धः यत्र भवति तत्र इतरेतरयोगः भवति इति उच्यते। क्व? समासप्रकरणे। तत्र उदाहरणं यथा धवखदिरौ छिन्धि। धवः एकः वृक्षः, खदिरः एकः वृक्षः, अनयोः उभयोः अपि छिन्धि, तत्र लोटलकारे मध्यमपुरुषे एकवचने क्रियापदं भवति। छिन्धि नाम अनयोः छेदनं कुरु इत्युच्यते। समीचीनं। तर्हि तत्र छेदनक्रिया या वर्तते तत्र एकत्र एव, नाम छेदन इति क्रिया, छेदन इति यः क्रियाविषयः वर्तते तस्मिन् एकस्मिन्नेव क्रियाविषये अथवा एकस्यामेव क्रियायां धवस्यापि अपि च खदिरस्य अपि अन्वयः नाम सम्बन्धः वर्तते। अतः तत्र इतरेतरयोगः इति अर्थः भवति च इत्यस्य। इतरेतरं नाम अन्यतरस्य परस्परम् अत्र कस्यचित् नाम अन्यतरस्य नाम एकस्यापि अपरस्यापि एकत्र अन्वयः भवति। अतः तस्य नाम इतरेतरः इति उच्यते। इतरेतरयोगः इति उच्यते तस्य चकारस्य। तस्मिन् एव चार्थे च द्वन्द्वः भवति इति अग्रे पठिष्यते। एवं तर्हि अत्र कथयति, पश्यन्तु, न चैवं सति मिलितयोः एकत्र अन्वयाभावात् कथमिह द्वन्द्वः इति वाच्यं। नाम अत्र एवं शङ्का क्रियमाणा अस्ति भोः। का शङ्का इति चेत् भोः तत्र आद्यन्तौ अनयोः द्वयोः एकत्र अन्वयः नास्ति खलु। तत्र आदिः यः वर्तते तस्य अन्वयः क्व वर्तते? टिति। एवं खलु। एवमेव अन्त इत्यस्य अन्वयः क्व वर्तते? कित् इत्यत्र। यदि आदिः अन्तः अनयोः द्वयोः अपि अन्वयः टित् इत्यत्र अन्वयः भवति स्म, यथा धवखदिरौ छिन्धि, उभयोः अनयोः अपि छेदने अन्वयः वर्तते, धवस्यापि खदिरस्यापि। तद्वत् अत्र नास्ति। तद्वत् अत्र तु आदि इत्यस्य अन्वयः कित् इत्यत्र वर्तते, अन्त इत्यस्य अन्वयः, क्षन्तव्यः, आदि इत्यस्य अन्वयः टित् इत्यत्र वर्तते, अन्त इत्यस्य अन्वयः नाम सम्बन्धः कित् इत्यत्र वर्तते। अतः एतादृशे अन्वये जाते नाम पृथक् पृथक् स्थले अन्वये जाते सम्बन्धे जाते अत्र द्वन्द्वः कथं न युज्यते खलु। कुतः? यतः इतरेतरयोगस्य लक्षणं तत्र उच्यते परस्परं मिलितानाम् एकत्र एव अन्वयः, एकस्यां क्रियायाम् एव अन्वयः अथवा कस्मिंश्चित् एकस्मिन् विषये एव अन्वयः। अत्र तु आदि इत्यस्य सम्बन्धः टित् इत्यत्र, अन्त इत्यस्य सम्बन्धः कित् इत्यत्र। अतः अनयोः द्वयोः धवखदिरौ छिन्धि इत्यादिवत् अथवा
घटपटौ आनय इत्यादिवत् एकस्यामेव क्रियायाम् अथवा एकत्र एव अन्वयः नास्ति। अतः कथम् अत्र सम्बन्धः, कथम् अत्र द्वन्द्वसमासः वक्तुं शक्यते? न खलु शक्यते। नाम इति या आशङ्का केनचन क्रियमाणा वर्तते तस्य कृते उच्यमानम् अस्ति इति न च शङ्कनीयम् इति न च वाच्यं। तदेव उक्तं खलु, न चैवं सति मिलितयोः एकत्र अन्वयाभावात् कथमिह द्वन्द्वः इति वाच्यं। नाम एवं न वक्तव्यं, नाम एतादृशी शङ्का अत्र न कर्तव्या इति। यद्यपि भवता सम्यगेव पक्षः उपस्थाप्यमानः वर्तते, परन्तु तं पक्षम् आदाय भवान् अत्र कथयति अत्र यः द्वन्द्वः सूत्रकारेण कृतः सः द्वन्द्वः न युज्यते इति यद्भवता उच्यते तथा न वक्तव्यम्। अत्र व्याख्यानं कर्तव्यं। व्याख्यानबलात् अत्र द्वन्द्वस्य सङ्गतिः वक्तव्या। तद्व्याख्यानं च कथं, तद् अग्रे उच्यमानं वर्तते। पश्यन्तु, प्रथमतः समुदायरूपेण परस्परं युगलयोः अन्वयबोधमादाय द्वन्द्वप्रवृत्तौ सत्यां यथासङ्ख्यसूत्रपर्यालोचनया पुनः प्रत्येक अन्वयोपपत्तेः इति। नाम प्रथमतः समुदायरूपेण, नाम तत्र पूर्वं तु आद्यन्तौ इति अनयोः तत्र कश्चन समुदायविशेषः उच्यते। परस्परं युगलयोः, नाम तत्र युगलरूपौ एतौ वर्तेते, आदिः अन्तश्च। समीचीनम्। अन्वयबोधमादाय, नाम एतेषां कश्चन सम्बन्धविशेषः भवति, क्वचित् अन्वयः अस्ति, एतादृशं बोधं स्वीकृत्य द्वन्द्वप्रवृत्तौ सत्यां, नाम द्वन्द्वसमासस्य प्रवृत्तिः अत्र जायते, तस्यां प्रवृत्तौ सत्यां यथासङ्ख्यसूत्रपर्यालोचनया, नाम यथासङ्ख्यमनुदेशस्समानाम् इति सूत्रस्य पर्यालोचनया अथवा इति सूत्रस्य अत्र उपस्थित्या पुनः प्रत्येकान्वयोपपत्तेः, नाम अनन्तरं तत्र यथासङ्ख्यमनुदेशसमानम् इति सूत्रद्वारा अत्र उभयोः द्वयोः भिन्नभिन्नस्थलद्वये अन्वयः क्रियते इति। नाम आदि इत्यस्य अन्वयः टित् इत्यत्र, अन्त इत्यस्य अन्वयः कित् इत्यत्र इति यथासङ्ख्यमनुदेशसमानाम् एतदनन्तरं पश्चात्, नाम एतत् सूत्रानुसारं पश्चात् निर्णीयते। आदौ तु तत्र आद्यन्तौ यौ द्वौ मिलितौ स्तः तयोः उभयोः समुदायस्य, एकस्य कस्यचित् समुदायस्य टित्कितोः समुदाये अन्वयः अवगन्तव्यः, सम्बन्धः अवगन्तव्यः इति अभिप्रायः अस्ति पङ्क्तेः। नाम एकं युगलं यद् वर्तते आद्यन्तौ, तस्य द्वितीयेन युगलेन सह केन, टित्कितौ इत्यनेन सह साक्षात् अन्वयः वक्तव्यः। तत्र पृथक् पृथक् कृत्वा अन्वयः न वक्तव्यः। नाम अत्र समुदायगतः अन्वयः, सम्बन्धः स्वीकर्तव्यः। आद्यन्तौ इति एकः समुदायः द्वयोः, तयोः द्वयोः युगपत् अन्वयः टकितौ इति समुदायेन सह कर्तव्यः। तदा अत्र सम्बन्धः एकत्र एव सम्बन्धः भवति। नाम आद्यन्तौ इति अनयोः द्वयोः टकितौ इति एकस्मिन् एव समुदाये अन्वयः भवति इति तत्र प्रथमतया एवम् अन्वयं, नाम सम्बन्धं स्वीकृत्य अत्र अस्माभिः द्वन्द्वः कर्तव्यः। तर्हि कथयति, द्वन्द्वप्रवृत्तौ सत्यां यथासङ्ख्यसूत्रपर्यालोचनया, तदनन्तरम् अत्र यथासङ्ख्यमनुदेशस्समानाम् इति सूत्रम् उपस्थितं भवति। तत् सूत्रम् अत्र आगत्य पश्चात् निर्णयं करोति। आम् अस्तु, एषु अनयोः समुदाययोः तत्र प्रथमः यः वर्तते आदिः, तस्य अपरस्मिन् समुदाये यः प्रथमः वर्तते टित्, तत्र अन्वयः, यत्र यः द्वितीयः वर्तते अन्तः, तस्य अन्वयः कित् इत्यत्र भवति। कित् इत्यनेन सह तस्य सम्बन्धः भवति इति अस्माभिः तत्र ज्ञातव्यं भवति इत्यर्थः। नाम एवं रीत्या तत्र समुदाययोः परस्परं तत्र अन्वयबोधमादाय
समुदायरूपेण द्वयोः युगलयोः अत्र युगलद्वयं किम् आद्यन्तौ इति टकितौ इति च नाम अनयोः द्वयोः एवं रीत्या परस्परम् अन्वयमादाय द्वन्द्वस्य प्रवृत्तिः वक्तव्या कर्तव्या इति। तेन द्वन्द्वसमासस्य अत्र चारितार्थ्यं भवति नाम द्वन्द्वसमासः सङ्गतः इत्येव अत्र वक्तव्यं भवति इति। अग्रे कथयति एचो यवायावः इत्यादावप्येषैव गतिः नाम एचो यवायावः इत्यादौ अपि एषा एव गतिः भवति भोः इति। तत्र अयवायावः इति अस्ति द्वन्द्वः समीचीनं, परन्तु तत्र के सन्ति अय आय अय अयवायावः अय अव आय आव एवं खलु। एते ये चत्वारः वर्तन्ते तेषां चतुर्णाम् एकत्र एव अन्वयः अथवा सम्बन्धः न भवति वस्तुतः। तत्र अय इत्यस्य सम्बन्धः क्व ए इत्यत्र, अव इत्यस्य सम्बन्धः क्व ओ इत्यत्र, ऐ इत्यस्य सम्बन्धः क्व आय इत्यत्र, आव् इत्यस्य सम्बन्धः क्व औ इत्यत्र। तर्हि चतुर्णाम् एतेषाम् अयादीनां मिलितानाम् एकत्र एव अन्वयः नास्ति खलु। तर्हि कथं द्वन्द्वः, कथं तत्र अयवायावः इति द्वन्द्वः उच्यते वा न वा। परन्तु तत्रापि एवमेव समाधानं क्रियते। किं नाम प्रथमतः समुदायरूपेण तत्र परस्परम् एते ये चत्वारः वर्तन्ते तेषां चतुर्णाम् एचां यः समुदायः वर्तते एकः, तस्मिन् समुदाये तत्र अन्वयबोधम् आदाय द्वन्द्वः क्रियते इति। पश्चात् यथासङ्ख्यपरिभाषा आगत्य तेषां पृथक् पृथक् सम्बन्धः अस्ति इति निर्णयं करोति। द्वन्द्वप्रवृत्तौ तु एकस्य समुदायस्य अपरस्मिन् समुदाये अन्वयकारणात् समासः निर्बाधः भवति इत्युच्यते। समीचीनम्। अग्रे कथयति लोके तु एवं जातीयकप्रयोगः असाधुरेवेति भाष्यादिषु स्पष्टम्। लोके एवं रीत्या समासः न कर्तुं शक्यते। लोके तु यदि इतरेतरयोगः कर्तव्यः तर्हि अवश्यमेव तत्र तन्नाम कस्यचित् नाम द्वन्द्वघटितपदानाम् एकत्र एव क्वचित् अन्वयः अपेक्षितः। यथा घटपटौ पश्य, तत्र यथा अत्र स्थितिः वर्तते तद्वद् स्थितिः तत्र वक्तुं न शक्यते इति। तद्वत् तादृशानि उदाहरणानि लोके वक्तुं न शक्यन्ते इति। लोके तु सः नियमः अपेक्षितः एव, यः नियमः पूर्वपक्षिणा उक्तः, नाम तत्र द्वन्द्वघटितानां मिलितानाम् एकस्मिन् एव कस्मिंश्चित् विषये अथवा एकस्याम् एव क्रियायां क्वचित् अन्वये सत्येव इतरेतरयोगः भवति, नान्यथा इत्युच्यते। समीचीनम्। एवं तर्हि एषः कश्चन विशेषः अत्र उक्तः, परन्तु अस्य पूर्णतया अवगमनं तु मया पूर्वमपि यथा उक्तमेव। भवन्तः तत्र चार्थे द्वन्द्वः इति सूत्रं पठित्वा एव कर्तुं शक्ष्यन्ति। अतः यदि तु भवद्भिः पूर्वं पठितं तर्हि तु एषः विषयः भवतां बुद्धौ प्रविष्टः स्यात् इति अहं भावयामि। यदि नावगतः तर्हि तु चार्थे द्वन्द्वः इति सूत्रं यावत् प्रतीक्षणीयम्। अतः एव मया युक्तिः दर्शिता। सा च युक्तिः मया बहुत्र अग्रे वक्ष्यते। तत्र यदि भवन्तः पालयिष्यन्ति निश्चयेन भवतां शास्त्रबोधः संशयरहिततया भविष्यति, तत्र क्लेशः एव नास्ति। अतः चार्थे द्वन्द्वः इत्यत्र एकां पादटिप्पणीम् अङ्कन्या अधुनैव विलिख्य आगच्छन्तु, यत् मया तत्र आद्यन्तौ टकितौ इति सूत्रस्थः
समासविचारः किञ्चित् गत्वा पुनः द्रष्टव्यः वर्तते। तेन पूर्णतया स्पष्टता भविष्यति। भवतु। अग्रे कथयति, अत्रैव यथा संख्यसूत्रोपन्यासः युक्तः इति। नाम आद्यन्तौ टकितौ इति सूत्रात् पूर्वमेव तत्र यथा संख्यमनुदेशस्समानाम् इति सूत्रस्य उपन्यासः नाम तस्य सूत्रस्य व्याख्यानम् अत्रैव युज्यते स्म। यदि अत्रैव ग्रन्थकारः तत् सूत्रम् अत्रैव पठति स्म तर्हि अग्रे गत्वा सरलता भविष्यति स्म इति। समीचीनम् इति अस्ति अत्र कश्चन विशेषः। ओम् ततः अग्रे किं कथयति इति चेत् नाम एषा पङ्क्तिः उक्ता खलु, अत्रैव यथासङ्ख्यसूत्रोपन्यासः युक्तः इति। ततः परं इदानीम् अग्रे उदाहरणानि प्रस्तौति। एतावत्पर्यन्तं सूत्रस्य अर्थं, सूत्रे समासविचारः यः कृतः अस्ति तस्य समासविचारस्य च स्पष्टतां कृत्वा, नाम सः समासः युज्यते वा न वा इति सर्वं बोधयित्वा इदानीं कथयति, इदानीम् उदाहरणानि प्रस्तौति। अग्रे कथयति, आर्थधातुकस्येड्बलादेः भविता गणोः कुक्टुक्षरी प्राङ्क्षष्ठः इत्याद्युदाहरणम् इति इमानि उदाहरणानि भवन्ति इत्यर्थः। समीचीनं। पश्यामः, उदाहरणानां सिद्धिं कुर्मः। तत्र भविता इति एकम् उदाहरणम् अस्ति। भूधातुः, तस्मात् भू इति धातोः तत्र तृच् प्रत्ययः, नुल् त्रिचौ इत्यनेन तृच् प्रत्ययः क्रियते। भू त्रि इत्यवस्थायां तत्र आर्धधातुकस्येड्वलादेः इत्यनेन सूत्रेण किमुच्यते, आर्धधातुकसंज्ञकः यः भवति तस्य इट् इति भवति। परन्तु सः आर्धधातुकसंज्ञकः वलादिः अपेक्षितः। नाम तस्य आरम्भे वल् प्रत्याहारस्थः कश्चन वर्णः भवेत् इति। समीचीनम्। अतः तत्र भू तृच् इत्यवस्थायां तत्र तृच् इत्यस्य आर्धधातुकसंज्ञा वर्तते। तस्य तृ इति अवशिष्यते, चकारसेतुसंज्ञा भवति। स च वलादिः अस्ति, तस्य आरम्भे वल् प्रत्याहारस्थः वर्णः भवति। सः कः? त इति। अतः तस्य इट् भवतु इति उच्यते। केन? आर्धधातुकस्येड्वलादेः इत्यनेन। तर्हि तस्य इट् इति उक्तः। इट् इत्यस्य टकारस्य इत् संज्ञा भवति, इ इति अवशिष्यते। एषः इट् टित् अस्ति। कीदृशः अस्ति? टित् अस्ति। अतः टित् अस्ति इति कृत्वा आद्यन्तौ टकितौ इत्यनेन सूत्रेण तत्र सः टित् यस्य उक्तः वर्तते, कस्य उक्तः वर्तते? वलादेः आर्धधातुकस्य उक्तः वर्तते। सः वलादिः आर्धधातुकः कः? त। तृच्, तृच् इत्यस्य तृ इति वर्तते। अतः तस्य उक्तः, अतः तस्य आद्यवयवः भवति इति। अतः तस्य तृ इत्यस्य आदौ आगत्य तिष्ठति इत्यर्थः। तस्य एव च अवयवः सः भवति। अतः भू इ तृ इति स्थितिः जायते। भू इ तृ इत्यवस्थायां भू इत्यस्य सार्वधातुकार्धधातुकयोः इत्यनेन सूत्रेण गुणः भवति।
इको गुणवृद्धि इति परिभाषा सहकारेण सा परिभाषा भवद्भिः पठिता। सार्वधातुकार्धधातुकयोः इत्यस्य उदाहरणमपि पठितं। तादृशम् एव उदाहरणम् इदमपि भवति। समीचीनम्। अतः ऊ स्थाने ओ इति आगच्छति। भो इ त्रि। भो इत्यत्र ओकारस्य अवादेशः भवति। एचोयवायावः। भव इ त्रि मेलनेन भवित्री इति मूलशब्दः सिद्धः भवति। भवितृ इति मूलशब्दात् तत्र सुप्रत्ययः भवति। स्वादिकार्याणि सर्वाणि भवन्ति। तानि सर्वाणि शब्दाधिकारप्रकरणे पठिष्यन्ते। अतः भविता इति रूपं सिद्ध्यति पुंलिङ्गे। समीचीनं। तर्हि अत्र कः उक्तः? इट् उक्तः। कस्य उक्तः? वलादेः आर्धधातुकस्य तृ इत्यस्य उक्तः। अतः यस्य उक्तः टित् यस्य उक्तः तस्य आद्यवयवः भवति इति अस्माभिः आद्यन्तौ टकितौ इत्यस्य सूत्रार्थः कश्चन पठितः। अतः एषः टित् कः अस्ति? इट् इति अस्ति। तस्य इटः कः अवशिष्टः? ट इति अवशिष्टः। क्षन्तव्यः, इ इति अवशिष्टः। टकारस्य तु इति संज्ञा भवति। अतः सः इ तृ एतस्मात् पूर्वम् आगत्य तिष्ठति। भवितृ इति रूपं सिद्ध्यति। ततः पुल्लिङ्गे भविता इति रूपं तु भवति इति अस्माभिः उक्तम् एव। समीचीनं। अत्र यः विहितः यः उक्तः सः इट्, तस्य अपरं नाम भवति आगमः इति। एषः आगमः अस्ति इति कथं ज्ञायते? यतः आद्यन्तौ टकितौ इत्यत्र किमुक्तं? नाम तस्य आद्यवयवः भवति इति। नाम तस्य आदौ एव तद् आगत्य तिष्ठति इति। समीचीनं। नाम तं यस्य उक्तः तम् अपाकृत्य न तिष्ठति। नाम तस्य अपसारणं कृत्वा न तिष्ठति, परन्तु तेन सह तस्य सहायकः सन् तिष्ठति, तस्य मित्रवत् तिष्ठति, अपि च तस्य एव अवयवरूपत्वेन तिष्ठति। समीचीनं। नाम एते आगमाः उच्यन्ते। यस्य उक्ताः भवन्ति तस्य पूर्वमागत्य तिष्ठन्ति अथवा परतः आगत्य तिष्ठन्ति, एते सर्वेपि आगमाः इत्युच्यन्ते। आगमाः मित्रवत् भवन्ति। नाम यस्य उक्ताः भवन्ति तम् अपाकृत्य तस्य स्थाने न तिष्ठन्ति, परन्तु तेन सह एव क्वचित् अग्रे वा पृष्ठे वा टितः सन्ति यदि, तर्हि तस्मात् तस्य आदौ तिष्ठन्ति। यदि कितः वर्तन्ते तर्हि तस्य अन्ते आगत्य तिष्ठन्ति, परन्तु तस्य हानिं न कुर्वन्ति, तस्य ततः अपाकरणं न कुर्वन्ति इति एतादृशाः भवन्ति आगमाः, मित्रवत् आगमाः भवन्ति। एवमेव आदेशाः अपि भवन्ति, परन्तु आदेशाः तु शत्रुवत् भवन्ति। अर्थात् यस्य उक्ताः भवन्ति तम् अपाकृत्य, तं सर्वथा अपाकृत्य तस्य स्थाने एव आगत्य तिष्ठन्ति। तादृशानाम् आदेशानां परिचयं वयम् इको यणचि इत्यादिषु पठिष्यामः, अथवा स्थानेन्तरतमः अलोन्त्यस्य इत्यादीनां परिभाषाणां पठनसमये वयम् अग्रे ज्ञास्यामः। भवतु। एवं तर्हि टितः एकम् उदाहरणम् उक्तं। कितः अपि एतादृशानि बहूनि उदाहरणानि अग्रे द्रक्ष्यन्ते। अस्माभिः तु एकमेकम् उदाहरणमादाय सूत्रस्य प्रवृत्तिः अवगन्तव्या अस्ति। कितः उदाहरणं कथयति? णोः कुक्टुक्-शरि। यद्यपि गणोः कुक्टुक्-शरि इति सूत्रं कितः अपि उदाहरणं भवति, टितः अपि भवति, परन्तु अत्र कितः एव उदाहरणम् अग्रे प्रस्तूयमानं वर्तते। किं कथयति? णोः सूत्रस्य अर्थः कः? णोः नाम ङकारस्य कखगघज्ञ कवर्गचतुर्थः, णकारस्य च टठडढण टवर्गचतुर्थः, तयोः द्वयोः क्रमशः कुक् अपि च टुक् इति तत्र एतौ आगमौ भवतः। ङ इति वर्णः यदि वर्तते कवर्गचतुर्थः, तर्हि ङ इति वर्णस्य
कुक् इति आगमः भवति अथवा कुक् इति तस्य विहितः भवति। ण इति यदि वर्तते टवर्गचतुर्थः तर्हि तस्य टुक् इति भवति। वयं तु अत्र यः कित् वर्तते कुक् तस्य एव उदाहरणं स्वीकुर्मः। समीचीनं। तस्य उदाहरणम् अग्रे ददाति प्राङ्षष्ठः इत्याद्युदाहरणम् इति। तर्हि तत्र रूपम् अस्माभिः साधनीयमस्ति प्राङ्षष्ठः इत्येव। तत्र स्थितिः एवं भवति प्राङ् षष्ठः इति। तत्र प्राङ् इत्यस्य अन्ते कवर्गपञ्चमः दृश्यते क ख ग घ ङ इति। ङ इति कवर्गपञ्चमः। ततः परः नाम सूत्रेण किमुक्तं णोः कुग् ङकारस्य कुगागमः णकारस्य टुगागमः भवति कदा शरि परतः। यदा शर् परतः भवति शर् प्रत्याहारस्थः वर्णः यदा परतः भवति तदा। अत्र वयं पश्यन्तः स्मः प्राङ् इत्यस्मात् षष्ठः इति पदं परतः वर्तते। तस्य च आद्यं यत् व्यञ्जनं वर्तते तद्व्यञ्जनम् अस्ति ष इति। तच्च शर् प्रत्याहारे अन्तर्भवति इति वयं जानीमः। समीचीनम्। अतः अत्र ङ यः वर्तते प्राङ् इत्यत्र ङ यः वर्तते तस्य कुगागमः भवति कुक् इति। केन णोः कुक् टुक् शरि। अत्र कुक् उक्तः कस्य उक्तः ङकारस्य उक्तः। अतः तस्य ङकारस्य आद्यन्तौ टकितौ इति परिभाषाबलात् कित् यस्य उक्तः सः तस्य अन्तावयवः भवति इति खलु उक्तम्। अत्र कित् कः कुक् तस्य किम् अवशिष्यते क इति अवशिष्यते। ककारस्य अपि इत्संज्ञा भवति। उकारः तत्र उच्चारणार्थः वर्तते अतः क इत्येव अवशिष्यते। अतः कुक् कित् वर्तते सः कस्य उक्तः सः ङकारस्य उक्तः। अतः ङकारस्य कीदृशः सः अवयवः भविष्यति इति चेत् अन्तावयवः भविष्यति। अतः एषः क अर्थात् कुक् ङकारस्य अन्ते आगत्य तिष्ठति। अतः प्राङ्क् षष्ठ मेलनेन प्राङ्क्षष्ठः इति रूपं तत्र भवति। तत्र स्पष्टतायै व्याख्यात्रा प्राङ्क् षष्ठः इति लिखितं वर्तते विभज्य लिखितं वर्तते। वयं योजयित्वापि लेखितुं शक्नुमः। नाम क्ष इति भवति क्षत्रियादौ यः क्ष श्रूयते तदपि लेखितुं शक्नुमः। प्राङ्क्षष्ठः एवं मिलित्वापि योजयित्वापि वयम् अस्य उदाहरणस्य लेखनं वा उच्चारणं वा कर्तुं शक्नुमः। अतः एतादृशानां प्रयोगानां रूपसाधनवेलायां कुगादयः ये आगमाः भवन्ति ते कितः ये आगमाः भवन्ति कुगादयः ते यस्य उक्ताः भवन्ति तस्य अन्तावयवत्वेन तिष्ठन्ति इति तत्र अर्थः लभ्यते। समीचीनम्। अग्रे कश्चन विषयः उच्यमानः वर्तते। एतावत्पर्यन्तं तु अस्माभिः उदाहरणानि पठितानि। अग्रे यः विषयः उच्यमानः वर्तते तं विषयं भवन्तः शृण्वन्तु। पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति षष्ठे स्थाने योगा इत्यस्य अनन्तरस्य एव अयम् अपवादः प्रत्ययः परश्च इत्यनेन तु परत्वात् इदं बाध्यते। तेन चरेष्टः गापोष्टक् इत्यादयः पराः एव भवन्ति इति। समीचीनम्। एकः न्यायः अस्ति। अत्रैव यदि अवगन्तुं भवन्तः प्रयत्नं करिष्यन्ति तर्हि अग्रे गत्वा अतीव सरलता भविष्यति सन्धिप्रकरणे। आदौ न्यायः अस्माभिः अवगन्तव्यः वर्तते। ततः परम् अस्माभिः अत्र अस्याः पङ्क्तेः समन्वयनं कर्तव्यम् अस्ति। पुरस्तात् अपवादाः
अनन्तरान् विधीन् बाधन्ते न तु उत्तरान् इति। अपवादः नाम बाधकशास्त्रं। सामान्येन क्वचित् पूर्वमपि चर्चा प्रवृत्ता आसीत्। उत्सर्गशास्त्रम्, अपवादशास्त्रं, यस्य शास्त्रस्य येन बाधः क्रियते तद् बाध्यमानं शास्त्रम् उत्सर्गशास्त्रं भवति। येन बाधः क्रियते तद् बाधकं शास्त्रम् अपवादशास्त्रं भवति। तस्य च विशेषेण लक्षणम् अस्माभिः यत्र आगमिष्यति अग्रे टीकायां वा मूले वा तत्र समन्वयनं करिष्यते। अपवादस्यापि लक्षणं भवति। येन नाप्राप्ते यो विधिरारभ्यते स तस्य अपवादः इति परिभाषा एव काचिद् वर्तते। एषापि काचित् परिभाषा एव वर्तते। का? पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते न तु उत्तरान्, नोत्तरान् इति। एवं खलु? अर्थः कः? नाम पुरस्तात् नाम पुरतः ये अपवादाः भवन्ति, नाम बाधकशास्त्राणि यानि भवन्ति तानि, ते अपवादाः तेषां ये अनन्तरविधयः वर्तन्ते अथवा तेभ्यः अनन्तरं विद्यमानाः ये विधयः वर्तन्ते तानेव विधीन् बाधन्ते। नाम तेषाम् एव ते अपवादाः भवन्ति, बाधकाः भवन्ति। न तु उत्तरान्, नाम अनन्तरात् अपि अग्रे विद्यमानं भवति उत्तरं। नाम उत्तराणां शास्त्राणां बाधः न क्रियते कैः? अपवादैः। परन्तु तेषाम् अनन्तरं विद्यमानानि यानि शास्त्राणि वर्तन्ते तेषाम् एव बाधः क्रियते कैः? अपवादैः। आदौ अस्य न्यायस्य अथवा अस्याः परिभाषायाः अवगमनात् अपि पूर्वं तत्र पुरस्तात्, अनन्तरम्, अपि च उत्तरम् अथवा उत्तरः, एतेषां शब्दानाम् अर्थः ज्ञातव्यः। कस्मिन् अर्थे एते व्यवह्रियन्ते? अत्र पुरस्तात्वम् अथवा अनन्तरत्वम् अथवा उत्तरत्वम् इत्यादि सर्वम् अष्टाध्याय्याः सूत्रस्य क्रमानुसारं निश्चीयते। आदौ सङ्ख्यायां पश्यामः। सामान्यलौकिकसङ्ख्यायाम् अहं पश्यामि, अहं भवतां कृते वदामि। सरलः अस्ति विषयः, ध्यानेन शृण्वन्ति यदि अत्रैव अवगमनं भविष्यति। अग्रे तु लाभः भविष्यति, सौकर्यं भविष्यति। अस्तु, सङ्ख्याः सन्ति खलु? 1, 2, 3, 4, 5, 6 इत्यादीनि। तत्र सङ्ख्यायां तत्र नाम एतासु सङ्ख्यासु या सङ्ख्या प्रथमतः आगच्छति सा सङ्ख्या पुरतः विद्यमाना सङ्ख्या अस्ति इति अवगन्तव्यम्, अथवा पुरस्तात् सा सङ्ख्या अस्ति इति अवगन्तव्यम्। या सङ्ख्या ततः अनन्तरम् आगच्छति सा सङ्ख्या अनन्तरसङ्ख्या वर्तते। समीचीनं। यथा 1 इति सङ्ख्या पुरतः वर्तते, नाम पुरस्तात् वर्तते। इतोपि प्रकारान्तरेण कथयामि यदि प्रथमा सङ्ख्या एषा वर्तते, अतः प्रथमतया यः भवति तस्य तत्र पुरस्तात् इति व्यवहारः क्रियते। नाम एषः पुरस्तात् वर्तते, अथवा इदं सूत्रम्, इदं शास्त्रं पुरस्तात् वर्तते इति। तदनन्तरं का सङ्ख्या वर्तते? 2 इति। 2 इति सङ्ख्या अनन्तरसङ्ख्या वर्तते। कस्याः सङ्ख्यायाः कृते? 1 इत्यस्याः सङ्ख्यायाः कृते 2 इति सङ्ख्या अनन्तरं विद्यमाना सङ्ख्या वर्तते। अतः अनन्तरम् अत्र किं वर्तते? 2 इति। 2 एतदनन्तरं का सङ्ख्या वर्तते? 3। समीचीनम्। अतः 3 इति या सङ्ख्या वर्तते सा सङ्ख्या उत्तरसङ्ख्या वर्तते। परन्तु कस्याः कृते? 1 इति सङ्ख्याः कृते। 1 इति सङ्ख्यायाः कृते
द्वे इति अनन्तरसङ्ख्या वर्तते, तस्याः एकम् इति सङ्ख्यायाः कृते त्रीणि इति उत्तरसङ्ख्या वर्तते। समीचीनम्। अष्टाध्याय्याः सूत्रेषु अपि तद्वदेव। प्रथमं सूत्रं किं? वृद्धिरादैच्। तस्य सूत्रस्य अनन्तरसूत्रं किं वर्तते इति चेत् अदेङ्गुणः। वृद्धिरादैच् इत्यस्य सूत्रस्य कृते उत्तरसूत्रं किं वर्तते इति चेत् तत्र इको गुणवृद्धिः इति। समीचीनं। तच्च एकत्र एव एते त्रयः अपेक्षिताः इति नास्ति। तत्र पुरस्तात् संख्या 5 अपि भवितुमर्हति। 5 एतदनन्तरं या कापि संख्या अनन्तरसंख्या भवितुमर्हति। 50 अपि भवितुमर्हति, 40 अपि भवितुमर्हति। चिन्तयन्तु, यदि पुरतः विद्यमाना संख्या वर्तते 1 इति, तस्याः कृते उत्तरसंख्या वर्तते 40 इति, तर्हि तस्याः संख्या क्षन्तव्या अनन्तरसंख्या वर्तते 40 इति, कस्याः? 1 इत्यस्याः। तर्हि तस्याः उत्तरसंख्या 140 अपि भवितुमर्हति, 100 अपि भवितुमर्हति। परन्तु 40तः पूर्वं 30 वा 20 वा इति उत्तरसंख्या न भवितुमर्हति। अतः क्रमशः एव अत्र एकस्मात् परं यद् वर्तते तदेव अत्र अनन्तरत्वं भजते, साक्षात् तस्मात् परं यद् वर्तते तदेव उत्तरत्वं भजते इति नास्ति। आम्, परन्तु यस्य अनन्तरत्वम् उच्यते तत् पुरस्तात् विद्यमानायाः संख्यायाः अनन्तरमेव भवतु। साक्षात् अनन्तरं भवतु अथवा 5 संख्याः 10 संख्याः विहाय वा अनन्तरं भवतु। अपि च या उत्तरसंख्या वर्तते सा संख्या पूर्वसंख्यायाः या अनन्तरसंख्या वर्तते तस्याः अनन्तरसंख्यायाः उत्तरतः एव भवतु। तत् साक्षात् चिन्तयन्तु, एकसंख्यायाः अनन्तरसंख्या 40, ततः अनन्तरमेव उत्तरसंख्या आगच्छति। सा 50 अपि भवितुमर्हति, 150 अपि भवितुमर्हति, 1000 अपि भवितुमर्हति, 100 अपि भवितुमर्हति, 1,00,000 अपि भवितुमर्हति। तद्वदेव सूत्रेषु अपि। वृद्धिरादैचित्यस्य सूत्रस्य अनन्तरसूत्रं यदि अदेङ्गुणः इति अस्ति तर्हि उत्तरसूत्रम् इको गुणवृद्धिः। यदि वृद्धिरादैच् इत्यस्य अनन्तरसूत्रत्वेन अस्माभिः इको गुणवृद्धिः इति स्वीक्रियते तर्हि उत्तरसूत्रं तुल्यास्य प्रयत्नं सवर्णम् इति वा भवितुमर्हति, स्वं रूपं शब्दस्य शब्दसंज्ञा इति वा भवितुमर्हति, अथवा पञ्चमाध्यायस्थं किमपि सूत्रं, षष्ठाध्यायस्थं वा किमपि सूत्रं भवितुम् अर्हति। भवद्भिः पुरस्तात् अपवादन्यायः अत्र सम्यक्तया अवगन्तव्यः। यतः अग्रे यत्र चर्चा आगमिष्यति तत्र अहम् अत्र गत्वा स्मरन्तु इति वदिष्यामि। एतावत् विस्तरेण कदाचित् अग्रे गत्वा पुरस्तात् न्यायस्य बोधनम् अहं न कुर्यां। कुतः? अधुना बोधितं तर्हि तत्र गत्वा सामान्येन वदिष्यामि। इदं पुरस्तात् वर्तते, इदम् अनन्तरशास्त्रं वर्तते, इदम् उत्तरशास्त्रं वर्तते। समीचीनम्। एवं तर्हि भवन्तः अग्रिमा या पङ्क्तिः अत्र उच्यमाना वर्तते तत्र आदौ इदं निश्चिन्वन्तु, यद् अहं वदामि तद् आदौ बुद्धौ स्थापयन्तु। आद्यन्तौ टकितौ इति सूत्रम् अष्टाध्याय्यां कुत्र वर्तते इति चेत् प्रथमाध्यायः वर्तते, प्रथमपादः वर्तते, 46 तत् सूत्रं भवति। समीचीनम्। द्वितीयं सूत्रम् अहं पृच्छामि भवतां कृते। लिखन्तः गच्छन्तु। संख्यासहितं सूत्रं पुस्तके लिखन्तः भवन्तु, टिप्पणीपुस्तिकायां। द्वितीयं सूत्रं पृच्छामि। षष्ठीस्थाने योगा इति सूत्रं कुत्र वर्तते इति चेत् प्रथमाध्यायस्य प्रथमपादस्य 49 सूत्रं भवति। किञ्चित् कानिचन सूत्राणि अग्रे पठामः चेत् ततः परं तत्र षष्ठीस्थाने योगा इति सूत्रं लभ्यते। 49 सूत्रं नाम
पूर्वं किं सूत्रं वर्तते आद्यन्तौ टकितौ, ततः अनन्तरं किं सूत्रं वर्तते षष्ठीस्थाने योगा इति। तदनन्तरम् अहं वदामि प्रत्ययः इति सूत्रम् अष्टाध्याय्यां क्व वर्तते इति पश्यन्तु। इति चेत् भवतां पुरतः यदि अष्टाध्यायी अस्ति, अष्टाध्याय्याः पारायणं भवन्तः कुर्वन्तः भवन्ति, तर्हि भवतां स्पष्टता भविष्यति। यदि सद्यः अष्टाध्यायी पुरतः नास्ति, न ज्ञायमानं वर्तते, तर्हि अहं तत्र वदामि तृतीयाध्यायस्य प्रथमपादस्य प्रथमं सूत्रं भवति किं? प्रत्ययः। द्वितीयं सूत्रं भवति परश्च। आभ्यां द्वाभ्यां सूत्राभ्यां किं कथ्यते नाम प्रत्ययः यस्य अथवा यस्मात् उक्तः भवति सः परः एव भवति, पूर्वं न भवति, तस्मात् परतः एव भवति इति तयोः अर्थः। यथा रामशब्दात् सु इति प्रत्ययः भवति, सः परतः एव भवति। समीचीनम्। अत्र एषु त्रिषु सूत्रेषु आद्यन्तौ टकितौ इति, षष्ठीस्थाने योगा इति, प्रत्ययः प्रत्ययः परश्च इति सद्यः भवन्तः एकमेव सूत्रम् अवगच्छन्तु। सूत्रद्वयम् अस्ति, परन्तु एकमेव अवगच्छन्तु। तर्हि सूत्रत्रयम् अस्ति। एषु पुरस्तात् किं सूत्रम् अस्ति यदि अहं पृच्छामि भवतां कृते, भवतां पुरतः सङ्ख्या अस्ति, भवन्तः सङ्ख्यां दृष्ट्वा वदिष्यन्ति आद्यन्तौ टकितौ इति सूत्रं पुरस्तात् वर्तते। समीचीनम्। ततः अहं वदामि अनन्तरं सूत्रम्, अहं पृच्छामि अनन्तरं सूत्रं किं वर्तते, भवन्तः द्रक्ष्यन्ति आम् षष्ठीस्थाने योगा इति आद्यन्तौ टकितौ एतत् सूत्रानन्तरं पठितम् इति कृत्वा साक्षात् अनन्तरम् इति न, परन्तु कानिचन सूत्राणि सन्ति मध्ये, ततः परम् इदं सूत्रं पठितम्, अतः तत् सूत्रम् अत्र अनन्तरसूत्रं भवति। अहं पृच्छामि आद्यन्तौ टकितौ इत्यस्य कृते उत्तरसूत्रं किं भवति? षष्ठीस्थाने योगा इति वा प्रत्ययः परश्च इति वा? तर्हि भवन्तः वदन्ति आम् प्रत्ययः परश्च इति उत्तरसूत्रत्वेन भवति। समीचीनम्। अतः आम् किं पुरतः विद्यमानं स्वीकर्तव्यं, किम् अनन्तरं विद्यमानं स्वीकर्तव्यं, किं च उत्तरतः विद्यमानं स्वीकर्तव्यं, तत्सर्वं प्रसङ्गानुरोधेन भवति, विवक्षानुसारञ्च भवति। अस्तु, मध्ये तेषु कश्चन सम्बन्धः अपि द्रष्टव्यः भवति। तत्सम्बन्धम् आदाय तत्र पुरस्तात् विद्यमानत्वम्, अनन्तरं विद्यमानत्वम् अथवा उत्तरतः विद्यमानत्वं च स्वीक्रियते। ते विषयाः अग्रेपि भवतां स्पष्टाः भविष्यन्ति। तर्हि अत्र पुरस्तात् विद्यमानं शास्त्रम् आद्यन्तौ टकितौ अपवादशास्त्रं भवति, नाम बाधकं शास्त्रं भवति। कस्य? षष्ठीस्थाने योगा इत्यस्य। परन्तु अस्य प्राप्तिः नाम अपवादत्वस्य प्राप्तिः प्रत्ययः परश्च इत्यत्रापि जायमाना अस्ति क्वचित् केषुचित् स्थलेषु, परन्तु तत्र नापेक्षिता। नाम सरलतया कथयामि, यदि आद्यन्तौ टकितौ इति सूत्रं तत्र षष्ठीस्थाने योगा इत्यस्य सूत्रस्य एव बाधकं सूत्रं भवति। तत्सूत्रं प्रत्ययः परश्च इति नियमस्य बाधकं सूत्रं न भवति। नियमः वा अधिकारः वा अग्रे ज्ञास्यते। अधिकारेण कश्चन नियमविशेषः तत्र उच्यते, अग्रे ज्ञास्यते। तस्य तु अपवादसूत्रम् इदं न भवति। किम्? आद्यन्तौ टकितौ। कुतः? परिभाषा अस्ति। का परिभाषा अस्ति? पश्यन्तु।
पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते न तु उत्तरान्। तर्हि पुरस्तात् अपवादः अत्र कः वर्तते? आद्यन्तौ टकितौ। सः अपवादः अनन्तरान् विधीन्, अनन्तरतः अनन्तरम् अत्र कः विधिः विद्यमानः वर्तते इति चेत् षष्ठीस्थाने योगा, तस्य एव बाधकः भवति तत्र आद्यन्तौ टकितौ इति विधिः अथवा इति सूत्रं बाधकं भवति। अनन्तरं विद्यमानः तत्र कः? प्रत्ययः परश्च। तस्य न तु उत्तरान्, नाम तस्य उत्तरस्य बाधकस्तु न भवति इति। नाम अयं पुरस्तात् विद्यमानः आद्यन्तौ टकितौ इति अपवादः नाम बाधकः षष्ठीस्थाने योगा इति एतं विधिम् एव बाधते। नाम षष्ठीस्थाने योगा इति सूत्रम् एव बाधते, नाम तेन प्राप्यमाणं कार्यम् एव बाधते, न तु उत्तरतः विद्यमानं विधिं कं प्रत्ययः परश्च इत्यस्य बाधं तन्न करोति इति। समीचीनम् इति सामान्येन अस्माभिः अवगतं। नाम आद्यन्तौ टकितौ षष्ठीस्थाने योगा इत्यस्य एव बाधकं भवति, प्रत्ययः परश्च इति एतस्याः व्यवस्थायाः बाधकं तु न भवति इति। समीचीनम्। अधुना पश्यन्तु पङ्क्तिं। पुरस्तात् अपवादाः, पुनः पठन्नस्मि। पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति। नाम इति न्यायानुसारेण षष्ठीस्थाने योगा इत्यस्य अनन्तरस्य एव अयम् अपवादः। षष्ठीस्थाने योगा इति अनन्तरशास्त्रं भवति इति कृत्वा कुतः अपवादः तदहम् अत्रैव बोधयामि इदानीं। यद्यपि अयं विषयः पूर्णतया षष्ठीस्थाने योगा इति परिभाषां पठित्वा स्पष्टः भविष्यति। पश्यन्तु, आर्धधातुकस्य इट् वलादेः इत्युक्तं खलु भविता इत्यत्र। आर्धधातुकस्य इति तत्र षष्ठी विभक्तिः अस्ति। अतः षष्ठी यत्र श्रूयते तत्र षष्ठीस्थाने योगा इति परिभाषा उपतिष्ठते, सा परिभाषा उपस्थिता भवति, पठिष्यते अग्रे अस्माभिः विस्तरेण। षष्ठीस्थाने योगा इति परिभाषा किं कथयति यत् तत्र षष्ठ्यन्तं यत् पदं वर्तते तस्मात् भवद्भिः अयमर्थः स्वीकर्तव्यः, नाम तस्य स्थाने इत्यर्थः। तर्हि आर्धधातुकस्य वलादेः इत्यत्र षष्ठी विभक्तिः उक्ता। तर्हि अयमर्थः अत्र षष्ठीस्थाने योगा इति परिभाषया अत्र अयमर्थः स्यात् कः? वलादेः आर्धधातुकस्य स्थाने इट् भवतु इति। तथा चेत् भू त्रि इत्यवस्थायां त्रि एतस्मात् पूर्वम् आगत्य ई न स्थास्यति, परन्तु तस्य त्रि इत्यस्य स्थाने एव आगत्य ई स्थास्यति। तर्हि का स्थितिः लप्स्यते? भू ई गुणे सति भो ई, अवादेशे सति भव ई, भवि सुप्रत्ययः सस्यऋतविसर्ग सति भविः इति अनिष्टः प्रयोगः लप्स्यते। प्रयोगः कः अपेक्षितः? भविता। तच्च कदा सेत्स्यति? यदा त्रिच् तथैव तत्र स्थास्यति त्रि इति। तस्य च आद्यवयवत्वेन यदा इट् भविष्यति तदैव भविता इति रूपं सेत्स्यति। समीचीनं। परन्तु अत्र प्राप्ता का प्राप्ता? षष्ठीस्थाने योगा इति परिभाषा प्राप्ता। या परिभाषा एवं वक्तुम् उद्युक्ता, एवं कर्तुं च उद्युक्ता यत् समग्रं त्रिचम् अपाकृत्य एव तत्र तस्य स्थाने इट् तिष्ठतु। परन्तु षष्ठीस्थाने योगा इत्यस्याः इदं कुतन्त्रम् अत्र नापेक्षितम्। अतः षष्ठीस्थाने योगा इत्यस्य नियन्त्रणम् अथवा बाधकम् अथवा बाधां कर्तुं पाणिनिना अपवादः उक्तः। कः? आद्यन्तौ टकितौ टित्कितौ यस्य उक्तौ तस्य आद्यन्तावयवौ स्तः। अतः एतेन षष्ठीस्थाने योगाः इति
अनन्तरं विद्यमानस्य बाधः कृतः पुरस्तात् विद्यमानेन अपवादेन। अपवादः नाम बाधकः। कथं सः बाधकः भवति इति तु अग्रे ज्ञास्यते। तद् अहं विस्तरेण न अत्र कथयन्नस्मि, यतः अग्रे चर्चयिष्यते अपवादलक्षणमपि। येन न प्राप्ते यो विधिरारभ्यते स तस्य अपवादः भवति इति अग्रे ज्ञास्यते। अस्तु, एवं तर्हि अत्र षष्ठीस्थाने योग इत्यस्य बाधः भवतु एतदर्थं पुरस्तात् अपवादः एषः तस्य अपवादत्वेन तिष्ठति, अपवादत्वेन स्वीक्रियते। परन्तु कुतः तस्य अपवादत्वेन इदं स्थितम् इति चेत् टितः विषये तस्य अधिकारः, तस्य तत्र शक्तिः वर्तते। टितः विषये यदि षष्ठीस्थाने योग इति आगत्य यदि सर्वस्य स्थाने भवतु इति यदि वदिष्यति तर्हि आद्यन्तौ टकितौ इति सोढुं न शक्नोति। तस्य धावनमेव कारयति। ततः नैव इदं क्षेत्रं मम वर्तते, अतः अत्र यस्य टित् उक्तः सः तस्य आद्यवयवत्वेन तिष्ठतु, न तु तत् अपाकृत्य तिष्ठतु। एषा एव स्थितिः गणोः कुकुटुकुशरी इत्यत्र वर्तते। तत्र गणोः इत्यत्र षष्ठी अस्ति। तां षष्ठीं दृष्ट्वा श्रुत्वा वा षष्ठीस्थाने योगा धावति। ओह्, मया समग्रस्य ङकारस्य स्थाने तत्र कुगागमः कर्तव्यः, कुक् इति कर्तव्यः। तथा चेत् प्राङ्षष्ठः इति रूपं सेत्स्यति वा? न। तथा चेत् ङकारस्य स्थाने एव कुक् भविष्यति। तथा चेत् प्राक्षष्ठः इति अनिष्टः प्रयोगः भविष्यति। प्रयोगः कः अपेक्षितः? प्राङ्क्षष्ठः इति प्रयोगः अपेक्षितः। परन्तु तत्रापि षष्ठीस्थाने योगः यथा यथा तत्र आगन्तुम् उद्युक्तं जातं सूत्रं तस्य बाधः आद्यन्तौ टकितौ इत्यनेन क्रियते। गच्छ इतः, तव क्षेत्रं नास्ति, इदं मम क्षेत्रम् अस्ति। समीचीनम्। अतः अनन्तरं विद्यमानस्य तु बाधः क्रियते केन? आद्यन्तौ टकितौ इत्यनेन। समीचीनम्। परन्तु इदानीम् अस्य आद्यन्तौ टकितौ इत्यस्य सूत्रस्य क्वचिदन्यत्रापि प्राप्तिः जायमाना अस्ति। क्व इति चेत् अग्रे पश्यन्तु, पङ्क्तिं पठन्तु। कथयति षष्ठीस्थाने योग इत्यस्य अनन्तरस्य एव अयम् अपवादः इत्युक्तम्। अग्रे कथयति प्रत्ययः परश्च इति तु परत्वात् इदं बाध्यते। तेन चरेष्टः गोपाष्टक् इत्यादयः पराः एव भवन्ति इति। अत्र स्वारस्यं किं नाम प्रत्ययः परश्च इति यदस्ति इति एतेन सूत्रद्वयेन परत्वात् नाम परतः वर्तते। किं? प्रत्ययः परश्च इति सूत्रं परतः वर्तते अष्टाध्याय्याः क्रमे। कस्मात् परतः? आद्यन्तौ टकितौ इति सूत्रात् परतः वर्तते। विप्रतिषेधे परं कार्यं नाम परशास्त्रस्य बलीयस्त्वं भवति इत्युच्यते। तद् अग्रे पठिष्यते। नाम प्रत्ययः परश्च इत्यनयोः अपवादः आद्यन्तौ टकितौ न भवितुमर्हति। नाम तदर्थं तत्र आद्यन्तौ टकितौ इत्यस्य प्राप्तिः द्रष्टव्या अस्माभिः आदौ। तदनन्तरम् एषा पङ्क्तिः स्पष्टा भविष्यति। यथा चरेष्टः इति अस्ति, गापोष्टक् इति च वर्तते। तत्र चरेष्टः इत्यस्य एकम् उदाहरणम् अस्माभिः द्रष्टव्यं भविष्यति। गापोष्टक् इत्यस्यापि एकम् उदाहरणं द्रष्टव्यं भविष्यति। ततः परम् अत्र पङ्क्तेः समन्वयनं भविष्यति। चरेष्टः इति सूत्रं किं वदति? तत्र चरधातोः ट इति प्रत्ययः भवति। कदा? नाम अधिकरणे सुबन्ते उपपदे सति।
चरधातोः टप् प्रत्ययः भवति। यथा उदाहरणं वदामि, सूत्रार्थः यदि पूर्णतया नापि स्पष्टः तर्हि उदाहरणं पश्यन्तु। कुरुषु चरति इति कुरुचरः। तत्र कुरु इति अधिकरण उपपदे सति चर इति धातोः ट इति प्रत्ययः भवति। समीचीनं। ट इति कः वर्तते? प्रत्ययः वर्तते। स च कीदृशः वर्तते? टित् वर्तते। कः वर्तते? टित्। एवं खलु? तर्हि सः ट इति प्रत्ययः कस्य उक्तः अथवा कस्माद् उक्तः इत्येतत् चरधातोः उक्तः। तर्हि टित्वात् यस्य उक्तः वर्तते, नाम येन सह तस्य सम्बन्धः वर्तते, यस्य सः उक्तः वर्तते, तस्य आद्यवयवः स्यात्। एवं खलु? आद्यवयवः यदि स्यात् तर्हि ट इत्यस्य अ तत्र अवशिष्यते। तर्हि चर् इत्यस्य आदौ आगत्य तिष्ठेत्। तर्हि का स्थितिः स्यात्? कुरु अचर्। चर् इति रेफान्तं। कुरु अचर्। कुरु अनयोः यणसन्धिः स्यात्। कुर्वचर् इति अनिष्टः प्रयोगः स्यात्। प्रयोगः कः अपेक्षितः? कुरुचरः। नाम कुरुचर इति शब्दः साधनीयः अस्ति। स च कदा सेत्स्यति? यदा चर इत्यस्मात् परतः आगत्य ट प्रत्ययः स्थास्यति। एवं वा न वा? एवं तर्हि अत्र आद्यन्तौ टकितौ इत्यस्य प्रवृत्तिः भवेत् वा न वा इति जिज्ञासा जायते। इति चेत् न भवति। प्रवृत्तिः न भवति। कुतः न भवति? यतः तत्र प्रत्ययः परश्च इति एतां व्यवस्थां प्रबाध्य आद्यन्तौ टकितौ नोपतिष्ठते। कुतः? यतः तत्र पुरस्तात् अपवादन्यायेन षष्ठीस्थाने योगा इत्यस्य एव बाधं कर्तुं शक्नोति। कः? आद्यन्तौ टकितौ। न तु प्रत्ययः परश्च इति एतां व्यवस्थाम् अपि चरेष्ठः गापोष्टक इत्यादिषु बाधितुं शक्नोति। यतः न्यायः अस्ति खलु, पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते न तु उत्तरान्। प्रत्ययः परश्च इति एषः विधिः चरेष्ठः गापोष्टक इत्यादौ टप् प्रत्यये कर्तव्ये, टक् प्रत्यये वा कर्तव्ये उत्तरविधिः भवति। उत्तरविधित्वं च कथं परिगणनीयम् इति मया विस्तरेण पूर्वम् उक्तमेव वर्तते। अतः अत्र प्रत्ययः परश्च इत्यस्य अपवादत्वेन आद्यन्तौ टकितौ इति न भवति। अतः चरेष्टः इत्यादौ इत्यनेन विधीयमानः यः टप् प्रत्ययः सः टप् प्रत्ययः चरधातोः परतः एव भवति, न तु तस्मात् न तु तस्य आद्यवयवः भवति। सति टिति अपि, सः टित् अस्ति चेदपि। समीचीनम्। एतादृशमेव अन्यद् उदाहरणं पश्यन्तु। किमत्र उक्तं? गापोष्टक् इति खलु उक्तं। तत्र सामगः इति उदाहरणं प्रसिद्धं वर्तते। तत्र सामगायति इति सामगः, नाम साम्नः यः गायनं करोति सः सामगः इत्युच्यते। तर्हि सामन् इति उपपदे गा गै इति भवति। वस्तुतः गै इति धातोः टक् प्रत्ययः भवति। टकः अ अवशिष्यते। टकारस्य इति संज्ञा, ककारस्य इति संज्ञा। तर्हि सः अपि टित् अस्ति, यद्यपि किदपि अस्ति, परन्तु कित् अपि अस्ति खलु। सः कित् अस्ति इति कृत्वा यस्य उक्तः तस्य आद्यवयवः अपि स्यात् खलु। किदपि अस्ति, अतः अन्तावयवः अपि स्यात्। भवतु, अन्तावयवे क्लेशो नास्ति, परन्तु आद्यवयवः अपि स्यात्। तर्हि सामन् गै इत्यवस्थायां गै इत्यस्य उक्तः अस्ति गापोष्टक इत्यनेन कित्। गै इत्यस्य आद्यवयवत्वेन तिष्ठेत्। टकः अ अवशिष्यते। तर्हि सामन् अ गै इत्यवस्थायां सामन् इत्यस्य न लोपः प्रातिपदिकान्तस्य इत्यनेन लोपः। साम अ गै सवर्णदीर्घः सामा गै। सामागैः इति अनिष्टः प्रयोगः स्यात्। प्रयोगः कः अपेक्षितः? सामगः। स च कदा सेत्स्यति? यदा टक् प्रत्ययः यस्मात् विहितः वर्तते अथवा यस्य उक्तः वर्तते गै इति धातोः तस्मात् परतः एव आगत्य यदा सः स्थास्यति। परतः यदि आगत्य स्थास्यति तदा तु सामन्
गै टक् टकः अ अवशिष्यते एवं खलु। ततः गै इत्यस्य ऐकारस्य तत्र आकारः भवति। अग्रे तद्विधानं पठिष्यते। सामन् गा अ अस्य आकारस्यापि लोपः भवति। आतुलोपे इति च सामन् ग अ सामन् ग तत्र नकारस्य लोपः भवति। सामग सस्य ऋत्वविसर्गे सति सामगः इति रूपं सिद्ध्यति। समीचीनम्। अतः अत्र आद्यन्तौ टकितौ इत्यस्य प्रवृत्तिः न भवति। कुतः? यथा आद्यन्तौ टकितौ इति पुरतः उपविष्टः अपवादः नाम बाधकशास्त्रम्। अनन्तरं विद्यमानस्य षष्ठीस्थाने योग इत्यस्य तु बाधकं भवति, परन्तु अनन्तरं विद्यमानस्य प्रत्ययः परश्च इत्यादिकस्य चरेष्टः गापोष्टक इत्यादि क्षेत्रे बाधकं न भवति। कुतः? पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति न्यायाश्रयणेन। समीचीनम्। एवञ्च तत्र तर्हि अपि तु आद्यन्तौ टकितौ इत्यस्य एव बाधकौ भवतः कौ प्रत्ययः परश्च। कुतः? परत्वात् परशास्त्रस्य बलीयस्त्वं भवति इति कश्चन विचारः अत्र उक्तः। एतस्य विचारस्य व्याजेन अत्र पुरस्तात् अपवादन्यायः अपि अस्माभिः अवगतः। एतं न्यायं बुद्धौ भवन्तः अवश्यं स्थापयन्तु, यतः अग्रिमेषु प्रकरणेषु सन्धिप्रकरणे अपि अस्य मूले एव चर्चा करिष्यते। तत्र भवतां कश्चन तत्र किञ्चन सौकर्यं तत्र भविष्यति। अतः एतं विषयं भवन्तः अत्रैव यत्नेन स्पष्टीकुर्वन्तु। एवञ्च अद्यतनः पाठः अत्र समाप्तिं गच्छति। चतुर्थः पाठः एषः परिभाषाप्रकरणस्य भवति। अत्र मध्ये कदाचित् एतद् ध्वनेः विच्छेदः जातः आसीत्, अतः पर्यायद्वयेन एषः पाठः भवतां कृते लब्धः च वर्तते। अस्तु, तत्र मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।